तेन कृपेण मम सकल कुटुंबस्थित जनानां बालकानां वृद्धानां उत्तम आरोग्य दीर्घ आयुष्य प्राप्ति पूर्वक सकल विद्या अभ्यासे सुयश कीर्ति लाभ सिद्ध्यर्थं करिष्यमान अद्य दिने श्री गणेश चतुर्थी पुण्य पर्वकाल अंगभूतं गणेशोत्सव अंगभूतं अद्य दिने पार्थिव गजानन मूर्ति प्राण प्रतिष्ठा सहितस्य पूजन पूर्वक आरार्तिकंच अहम करिष्ये। समोर त्या तांब्याच्या ताट्यामध्ये सोडून द्यावं। तत्रानुसेतनादो महागणपती स्मरणं करिष्येत। हात जोडून गणपतीची प्रार्थना करावी। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानवशिषम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्धातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं यज्ञं तत्तो जायते सर्वं यज्ञं तत्तो शिष्ट त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार प्रत्ययः अर्धेन्द्रसिदं तारेण रुद्रम् एतत्त्वमनुस्वरूपम् नकार पूर्वरूपम् अकार